भो इष्ठां ते न मुक्तिं मिहेमस्वाहा ॐ भोर्भोवस्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि दि यो यो नः प्रचोदया स्वाहा इदं सवि मस्ते रुद्रमन्यवभुतो तैशवे नमः बाहुभ्यामुतते नमः स्वाहायम् ॐ याते रुद्रशिवा तनूरघोरापापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्तारिचाकशीः स्वाहा ॐ या गिरिशन्त हस्तेऽभिवर्षस्तवे शिवां गिरित्रतां कुरु मा हिंसि पुरुषं जगत् स्वाहा ॐ शिवेन वचसात्त्वा गिरिशाच्चा वदामसि यथा नः सर्वमिज्जगदयाक्ष्मदं सुमना असत् स्वाहा ्यगोचदधिवक्ता प्रथमो दैव्यो दैव्योऽधिषक अहीं च सर्वां जम्बयस्वराश्च दातु धान्यो धराची परातु वस्वाहा ॐ असौ यस्ताम्रो अरुणावृत बभ्रुः सुमङ्गलः हे चैनाकं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशा गम्भेडयी महे स्वाः ॐ असौ यो अवसत्पतिनीलग्रीवो विलोहितः उत्तेनं गोपा अदृश्यन्न दृश्यन् दहार्यः सदृष्टो मृडयाति नः स्वाहा ॐ नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधोये अस्य सत्त्वानो हन्तेभ्यो करं नमः स्वाहा ॐ प्रमुण्यधन्वनस्त्वमुभयोर्वार्योज्या याश्च ते हस्तैषवः परता भगवो वपस्वाहा ॐ विद्यद्धनुः कपर्दिनो विशल्यो बाणावाम् मुता अने इशवा या इष वा अधुरस्य निषद्गधि स्वाहा ॐ याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः श्वत्वस्मक्ष्मया फरिभुज स्वाहा ॐ परिते धन्मनो हेतिरस्मान्वृणत्व विश्वतः अधोय य इषुदिस्तवारे अस्मिन्निधेहि स्वाहा अवतत्य धनुष्वकं सास्राक्षसतेषु धे निचीर्या शल्यानान्मुखा शिवो सुमना ॐ नमस्त आयुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यान्तवधन्वने स्वाहा ॐ मानो महान्तमुतमानो अर्भकं मान उक्षितं मानो मदीः पितरं मोतमातरम् मानः प्रियास्तन्वो रुद्ररीरिशः स्वाहा ॐ मा केतनये मान आयुषि मानो गोषु मानो आश्वुरीरिषः मानो वीरान् रुद्रभामिनो वदीर्घविष्मन्तः सदमि त्वा ह वामहे स्वाहा ॐ नमो बहिरन्ये बाहवेशे नान्ये च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः षष्ठिञ्जरायद्विषीमते पधीनां पतये नमो नमो हरिकेशे पवितिने पुष्टानां पतये नमः स्वाहा ॐ नमो बब्लुषाय व्याधिने अन्नानां पतये नमो नमो भवस्य हैच्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सुताय हञ्चै वनानां पतये नमः स्वाहा ॐ नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भवस्तये वारि औस्र औषधीनां पतये नमो निमन्त्रिणि वाणिजाय कक्षाणाम् पतये नमो नि नि नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमः स्वाहा ॐ नमः कृत्साय तया धावते सत्त्वानाम् पतये नमो नमः सहमानाय निव्याधिनि अव्याधिनीनां पतये नमो नमो निशंगिने ककुभाय सेना पतए नमो नमो निचेरवे पिचयारणा पतए नम स्वाहा ॐ नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निषङ्गिने युषिधिमते तस्कराणां पतये नमो नमः जिगां जिगांसद्भ्यो मुष्णुतां पतये नमो नमो सिमद्भ्यो नक्तं चरद्भ्यो विकृन्तानां पतये नमः स्वाहा ॐ नम उष्णीषिने गिरिचराय कुलूञ्चानां पतये नमो नम इषुमद्भ्यो तन्वा िभ्यश्च वो नमो नम आतन्वनेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयुच्छद्भ्यो सदृभ्यश्च वो नमः स्वाहा ॐ नमो विसृजद्भ्यो विद्भुद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्यः आसीनेभ्यश्च वो नमो नमस्तिष्ठभ्यो दावद्भ्यश्च वो नमः स्वाहा ॐ नमः स्वभाभ्यः समापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः अव्यादिनीभ्यो विविधयन्तीभ्यश्च वो नमो नमः उगमाभ्यसृगंहतिभ्यश्च वो नमः स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो वृक्षेभ्यो कृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः स्वाहा ॐ नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमो शत्रुभ्यः संगृहीतृभ्यश्च वो नमो महा

नमः श्वभ्यः स्वपतेभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च स्वाहा ॐ नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीचयाय च शिबिस्था च नमो मीड़ेशुमते चवा ओं नम च वामनाय नमो बृहते चर्षीयसे च नमो वृद्धाय च नमो ग्रा ओम नमो आशबे चाजिराय चम श्रीघ्या चीभ्याय च नमो पूर्वज्ञाय च सावसाण्याय च नमो नादेयाय च द्विप्याय च ओम नमो जेस्थाय च कनिष्ठाय च नमो पूर्वजाय च परजाय च नमो मध्यमाय च च नमो जगन्याय च बुद्ध्याय च नमः नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च स्वाहा ओम नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेनाय च चातुरथाय च नम शूराय चावेदिने नमो बिल्मिने चवचिने नमो वर्मिने चरूथिने नम श्रुताय च नमो दुंदुभ्या

माश्रुत्याय चपत्याय च नमह काट्याय च निप्याय च नमह च सरस्याय च नमो मादेयाय च वस्यंताय च स्वाहा ओम नमः कुप््याय चवट्याय च नमो विद्याय च तप््याय च नमो मेध्याय च विज्जुताय च नमो वर्षाय च वर्षाय च स्वाहा ओम नमः वाच्याय च रेष्माय च नमो वास्तव्याय च वास्तुपाय च नमो सोमाय च रुद्राय च नमः समस्तायम्राय चारुणाय च स्वाहा ॐ नमो शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे बधाय च दूरे बधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तराय स्वाहा ओ नम शंभवाय मयो भवाय च नमः शंकराय च नमः शिवाय च शिवतराय चहा पार्याय चावर्याय च नमः व्रतरणाय चोत्तरणाय च नमस्तीर्थाय च पूल्याय च नमस्त्यष्ट्याय च पेण्याय च स्वाहा

नमः सुख्याय च हरिचाय च नम अपांसव्याय चरजस्याय च नमो लोप्याय चौलोप्याय च नमो वृक्स्याय च सूर्याय च स्वाहा ओम नमः प RNAय च पर्णशदाय च नम उद्कुर नमाय च विघ्नते च नमो अखितते च नमो प्रकितते च नम इशुकृद्यो धनुश्रुद्यस्य भो नमो नमः वह केरिकेभ्यो म् हृदयेभ्यो नमो विच्छिन्वत्केभ्यो नमो विच्छिन्नत्केभ्यो नम आनिर्धते स्वाहा ॐ द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेषां पशूनां मा भेर्मा रोज्मोचनः किं च नाम स्वाहा ॐ इमा रुद्राय चपसि कवर्दिनेक्षयद्वीराय पर

ूः शिवा विश्वाह वेशजी शिवा ऋतस्य वेषजीतया नो मृडजीवसे स्वाहा ॐ परिणो रुद्रस्य हेतुर्वृन् रक्तु परित्वेश्वस्य दुर्मदिरघोयोः अवस्थिरामशुवस्त्वस्वसनुश्वा मीडोस्तोकायतनयाय मृड स्वाहा शिवो न सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वपान आचरापि नाकमिभ्रदा स्वाहा ॐ ना विकिरिद्रविलोहिता नमस्ते अस्तु भगवः यास्ते सहस्रगम्भे तयोः यमन्निवस्तिता वपन्तु ताः स्वाहा सहस्रशो बाहोस्तवहेतयः तासामिशानो भगवः पराचीना मुखाकृति स्वाहा ॐ असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्याम् तेषाम् सहस्रयोजने वधन्वानि तन्मती स्वाहा ॐ अस्मिन् महत्यन्नवे अन्तरिक्षे भवा अधि ीलग्रीवा हसिति कण्ठादिवम् रुद्रामुपश्रिताः तेषागं सहस्रयोजने वधन्वानि तन्म नीलग्रीवा हसिति कण्ठाः शर्वा अधः क्षमाचराः ॐ ये वृक्षेषु शष्पिञ्जरानीलग्रीवा विलोहिताः सहस्रयोजने स्वाहा ॐ ये भूतानामधिपतयो विशिखासः कपद्दिनः ॐ येव धाम्पति रक्षय ऐलवृदा आयुर्युदः ते सागं सहस्रयोजने वधन्वानि तन्मसी स्वाहा ॐ ये दीर्धानि प्रचरन्ति सृपाहस्तानि शङ्गिनः तेषागम् सहस्रयोजने वन् तन्मसी स्वाहा ॐ ये अन्येषु विविधन्ति पात्रेषु विबतो जनान् तेषागम् सहस्रयोजने वन्वानि तन्मसी स्वाहा ॐ ये एतावन्तश्च भूयागं सश्चादिशोक्षरुद्रावितस्थिरे तेषाकम् सहस्रयोजने वन्वानि तन्मसि स्वाहा ॐ नमोऽस्तु रुद्रेभ्यो ये दिवि येषाम् वर्षमिषवः तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोऽतिचीर्दशोर्द्वाः तेभ्यो नमो अस्तु तेनोवन्तु तेनो मृणयन्तु तेऽयम् दिश्मो यश्च नो द्वेष्टितमेषां जम्भे दग्मह स्वाहा ॐ नमोऽस्तु रुद्रेभ्यो ये अन्तरिक्षे येषां वातैषवः तेभ्यो दश प्राचीर्दश दक्षिणादच प्रतीचीर्दशोऽचिद्दशोर्द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृणयन्तु तेऽम् विष्मो यश्च जम्बे दमः स्वाहा ॐ दुण्दुत्या। नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवः तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोऽचीर्दशोऽर्द्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयम् विष्णो यश्च नो द्वेष्टितमे जम्बे दद्मः स्वाहा इति नमकम् समाप्तम्